मनोज्वं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोज्वं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोज्वं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोज्वं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोज्वं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोज्वं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोज्वं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोज्वं जितेन्द्रियं बुद्धिमतां वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोज्वं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोज्वं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। तुल्यवेगं जितेन्द्रियं बुद्धिमतां वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोज्वं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोज्वं मारुततुल्यवेगं बुद्धिमतां वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोज्वं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वातात्मजं श्रीरामदूतं शरणं प्रपद्ये। मनोज्वं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोज्वं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोज्वं मारुततुल्यवेगं बुद्धिमतां वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोज्वं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोज्वं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वातात्मजं वानरयूथमुख्यं श्रीराम शरणं प्रपद्ये। मनोज्वं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोज्वं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोज्वं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां जं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोज्वं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वातात्मजं श्रीरामदूतं शरणं प्रपद्ये। मनोज्वं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोज्वं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वातात्मजं श्रीरामदूतं शरणं प्रपद्ये। मनोज्वं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोज्वं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोज्वं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोज्वं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोज्वं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोज्वं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोज्वं मारुत्तुल्यवेगं तेन्द्रियं बुद्धिं तविष्टं वातां जं वानरयूथ मुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोज्वं मारुत्तुल्यवेगं तेन्द्रियं बुद्धिं तविष्टं वातां जं वानरयूथ मुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोज्वं तेन्द्रियं बुद्धिं तविष्टं वातां जं वानरयूथ मुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोज्वं मारुत्तुल्यवेगं तेन्द्रियं बुद्धिं तविष्टं वातां जं वानरयूथ मुख्यं श्रीरामदूतं शरणं प्रपद्ये। मारुत्तुल्यवेगं तेन्द्रियं बुद्धिं तविष्टं वातां जं वानरयूथ मुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोज्वं मारुत्तुल्यवेगं तेन्द्रियं बुद्धिं तविष्टं वातां जं वानरयूथ मुख्यं श्रीरामदूतं शरणं प्रपद्ये। तुल्यवेगं जितेन्द्रियं बुद्धिं तविष्टं वातां जं वानरयूथ मुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोज्वं मारुत्तुल्यवेगं तेन्द्रियं बुद्धिं तविष्टं वातां जं वानरयूथ मुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोज्वं मारुत्तुल्यवेगं बुद्धिं तविष्टं वातां जं वानरयूथ मुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोज्वं मारुत्तुल्यवेगं जितेन्द्रियं बुद्धिं तविष्टं वातां यूथ मुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोज्वं मारुत्तुल्यवेगं जितेन्द्रियं बुद्धिं तविष्टं वातां जं वानरयूथ मुख्यं श्रीरामदूतं शरणं प्रपद्ये। मारुत्तुल्यवेगं जितेन्द्रियं बुद्धिं तविष्टं वातां जं वानरयूथ मुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोज्वं मारुत्तुल्यवेगं जितेन्द्रियं बुद्धिं तविष्टं वातां जं वानरयूथ मुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोज्वं मारुत्तुल्यवेगं बुद्धिं तविष्टं वातां जं वानरयूथ मुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोज्वं मारुत्तुल्यवेगं जितेन्द्रियं बुद्धिं तविष्टं वातां जं वानरयूथ मुख्यं श्रीरामदूतं शरणं प्रपद्ये। मारुत्तुल्यवेगं जितेन्द्रियं बुद्धिं तविष्टं वातां जं वानरयूथ मुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोज्वं मारुत्तुल्यवेगं जितेन्द्रियं बुद्धिं तविष्टं वातां जं वानरयूथ मुख्यं श्रीराम शरणं प्रपद्ये। मनोज्वं मारुत्तुल्यवेगं जितेन्द्रियं बुद्धिं तविष्टं वातां जं वानरयूथ मुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोज्वं मारुत्तुल्यवेगं जितेन्द्रियं बुद्धिं तविष्टं वातां जं वानरयूथ मुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोज्वं मारुत्तुल्यवेगं जितेन्द्रियं बुद्धिं तविष्टं जं वानरयूथ मुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोज्वं मारुत्तुल्यवेगं जितेन्द्रियं बुद्धिं तविष्टं वातां नरयूथ मुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोज्वं मारुत्तुल्यवेगं जितेन्द्रियं बुद्धिं तविष्टं वातां जं वानरयूथ मुख्यं श्रीरामदूतं शरणं प्रपद्ये। मारुत्तुल्यवेगं जितेन्द्रियं बुद्धिं तविष्टं वातां जं वानरयूथ मुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोज्वं मारुत्तुल्यवेगं जितेन्द्रियं बुद्धिं तविष्टं वातां यूथ मुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोज्वं मारुत्तुल्यवेगं जितेन्द्रियं बुद्धिं तविष्टं वातां जं वानरयूथ मुख्यं श्रीरामदूतं शरणं प्रपद्ये।